अथ त्रयोदशोऽध्यायः। विदुर जी के उपदेश से धृतराष्ट्र और गांधारी का वन में जाना। श्रुत उवाच विदुरस्तीर्थयात्रायां मैत्रेयादात्मनो गतिं ज्ञात्वा गाद्धास्तिनपुरं तयावाप्तविवित्सितः यावतः कृतवान् प्रश्नान् छत्ता कौसारवाग्रतः जातैकभक्तिर्गोविन्दे तेभ्यश्चोपररामः। तं बन्धुमागतं दृष्ट्वा धर्मपुत्रः सहानुजः धृतराष्ट्रो युयुत्सुश्च श्रुतः शारदवतः पृथा गांधारी द्रौपदी बृहमन् सुभद्रा चोत्तरा कृपी अन्याश्च जामयः पाण्डोर्ज्ञातयः ससुताः स्त्रियः प्रत्युज्जग्मुः प्रहर्षेण प्राणं तन्व इवागतम् अभिसंगम्य विधिवत् परिस्वङ्गाभिवादनैः मुमुचुः प्रेमबाष्पौघं विरहौत्कण्ठ्यकातराः राजा तमर्हयाञ्चक्रे कृताशनपरिग्रहं तं भुक्तवन्तं विश्रान्तमासीनं सुखमासने प्रश्रयावनतो राजा प्राह तेषां च शृण्वताम्। युधिष्ठिर उवाच अपि स्मरथ नो युष्मत्पक्षायाशमेधितान् विपद्गणान् द्विषाग्न्यादेर्मोचिता यत्समात्रिकाः कयावृत्त्या वर्तितं वश्चरद्भिः क्षितिमण्डलं तीर्थानि क्षेत्रमुख्यानि सेवितानीह भूतले भवद्विधा भागवतास्तीर्थभूताः स्वयं विभो तीर्थीकुर्वन्ति तीर्थानि स्वान्तहस्थेन गदाभृता अपि नः सुहृदस्तात् बान्धवाः कृष्णदेवताः दृष्टाः श्रुता वा यदवः सुपुरयां सुखमाशते इत्युक्तो धर्मराजेन सर्वं तत्समवर्णयत् यथानुभूतं क्रमशो विना यदुकुलक्षयं नन्वप्रियं दुर्विषहं नृणां स्वयमुपस्थितं नावेदयत स करुणो दुःखितान् द्रष्टुमक्षमः कञ्चित्कालमथावात्सीत् सत्कृतो देववत् सुखं भ्रातुर्ज्येष्ठस्य श्रेयस्कृत्सर्वेषां प्रीतिमावहन् अबिभ्रदर्यमादण्डं यथावदघकारिषु यावद्दधारशूद्रत्वं शापाद्वर्षशतं यमः युधिष्ठिरो लब्धराज्यो दृष्ट्वा पौत्रं कुलन्धरं भ्रातृभिर्लोकपालाभैर्मुमुदे परया श्रिया एवं गृहेषु सक्तानां प्रमत्तानां तदीहया अत्यक्रामद्विज्ञातः कालः परमदुस्तरः विदुरस्तदभिप्रेत्य धृतराष्ट्रमभाषत राजन्निर्गम्यतां शीघ्रं पश्येदं भयमागतं प्रतिक्रिया न यस्येह कुतश्चित् करिचित् प्रभो स एष भगवान् कालः सर्वेषां नः समागतः येन चैवाभिपन्नोऽयं प्राणैः प्रियतमैरपि जनः सद्यो विमुच्येत किमुतान्यैर्धनादिभिः पितृभ्रातृसुहृत्पुत्राः तास्ते विगतं वयः आत्मा च जरया ग्रस्तः परगेहमुपाससे अहो महीयसी जन्तुर्जीविताशायया भवान् भीमापवर्जितं पिण्डमादत्ते गृहपालवत् अग्निर्निसृष्टो दत्तश्च गरोदाराश्च दूषिताः हृतं क्षेत्रं धनं येषां तद्दत्तैर्शुभिः क्रियत् तस्यापि तव देहोऽयं कृपणस्य जिजीविषोः परैत्यनिच्छतो जीर्णो जरया वा शशि इव
गतस्त्वार्थमिमं देहं विरक्तो मुक्तबन्धनः अभिज्ञात गतिर्जह्यात् स वै धीर उदाहृतः यः शोकात् परतो वेह जात निर्वेदयात्मवान् हृदि कृत्वा हरिं गेहात् प्रव्रजेत् स नरोत्तमः अथोदीचीं दिशं यातु स्वैरज्ञात् गतिर्भवान् इतोर्वाक्प्रायसः कालः पुंसां गुणविकर्षणः एवं राजा विदुरेणानुजेन प्रज्ञाचक्षुर्बोधितया जमीढः छित्त्वा स्वेषु स्नेहपाशान् दृढिम्नो निश्चक्रां भ्रातृसन्दर्शिताध्वा पतिं प्रयान्तं सुबलस्य पुत्री पतिव्रता चानुजगाम साध्वी हिमालयं न्यस्तदण्डप्रहर्षं मनस्विनामिव शतसंप्रहारः अजातशत्रुः कृतमैत्रो हुताग्निर्विप्रान्नत्वातिलगो भूमिरुक्मैः गृहं प्रविष्टो गुरुवन्दनाय न चापश्यत् पितरौ सौबलीं च तत्र सञ्जयमासीनं पप्रच्छोद्विग्नमानसः गावल्गणे क्वनस्तातो वृद्धो हीनश्च नेत्रयोः अम्बा च हतपुत्रार्ता पितृव्य क्व गतः सुहृत् अपि मय्यकृतप्रज्ञे हतबन्धुः सभार्यया आसंसमानः समलं गङ्गायां दुःखितोपतत् पितर्युपरते पाण्डौ सर्वान्नः सुहृदः शिशून् अरक्षतां व्यसनतः पितृभ्यौ क्व गतावितः सूत उवाच कृपया स्नेहवैक्लव्यात् सूतो विरहकर्षितः आत्मेश्वरमचक्षाणो न प्रत्याहाति पीडितः विमृज्या श्रोणिपाणिभ्यां विष्टभ्यात्मानमात्मना अजातशत्रुं प्रत्युचे प्रभोः पादावनुस्मरन् संजय उवाच नाहं वेदविवसितं पित्रोर्वः कुलनन्दन गान्धार्या वा महाबाहो मुसितोऽस्मि महात्मभिः अथा जगाम भगवान् नारदः सह तुम्बुरुः प्रत्युत्थायाभिवाद्याः सानुजोऽभ्यर्चयन्निव युधिष्ठिर उवाच नाहं वेदगतिं पित्रोर्भगवान् क्व गतावितः अम्बावाहतपुत्रार्थ क्व गता च तपस्विनी कर्णधार इवापारे भगवान् पारदर्शकः अथापभासे भगवान् नारदो मुनिसत्तमः मा कञ्चन शुचो राजन् यदेश्वरवशं जगत् लोकाः सपालाय क्षेमे वहन्ति बलिमीशितुः सयुनक्ति भूतानि स एव वियुनक्ति च यथा गावो नसे प्रोतास्तन्त्यां बद्धाः स्वदामभिः वाक्तन्त्यां नामभिर्बद्धा वहन्ति बलिमीशितुः यथा क्रीडोपस्कराणां संयोगविगमाविह इच्छया क्रीडितुः स्यातां तथैवेशेच्छया नृणाम् यन्मन्यसे ध्रुवं लोकमध्रुवं वा न चोभयं सर्वथा न हि शोच्यास्ते स्नेहादन्यत्र मोहजात् तस्माज्जह्यङ्गवैक्लव्यमज्ञानकृतमात्मनः कथं त्वनाथाः कृपणा वर्तेरंस्ते च मां विना कालकर्मगुणाधीनो देहोऽयं पाञ्चभौतिकः कथमन्यास्तु गोपाये सर्पग्रस्तो यथा परम् अहस्तानि सहस्तानामुपदानि चतुष्पदां फल्गूनि तत्र महतां जीवो जीवस्य जीवनं
तदिदं भगवान् राजन्येकयात्मात्मनां स्वदृक् अन्तरोऽनन्तरो भाति पश्यतं माययोरुधा। सोऽयमद्य महाराज भगवान् भूतभावनः कालरूपोऽवतीर्णोऽस्यामभावाय सुदद्विषाम्। निष्पादितं देवकृत्य मम शेषं प्रतीक्षते तावद् यूयमवेक्षध्वं भवेद् यावदिहेश्वरः। धृतराष्ट्रः सह भ्रात्रा गान्धार्या च स्वभार्यया दक्षिणेन हिमवत् ऋषीणामाश्रमं गतः। श्रोतोभिः सप्तभिर्या वै स्वधुर्निः सप्तधा व्यधात्। सप्तानां प्रीतये नाना सप्तश्रोतः प्रचक्षते। स्नात्वानुशवनं तस्मिन् हुत्वा चाग्निन्यथा विधि। अभक्ष उपशान्तात्मा स आस्ते विगतैषणः। जितासनो जितश्वासः प्रत्याहृत षडिन्द्रियः। हरिभावनया ध्वस्तरजः सत्त्वतमोमलः। विज्ञानात्मनि संयोज्य क्षेत्रज्ञे प्रविलाप्यतं ब्रह्मण्यात्मानमाधारे घटाम्बरमिवाम्बरे। ध्वस्तमाया गुणोदरको निरुद्ध करुणाशयः। निवर्तितखिलाहार आस्ते स्थाणुरिवाचलः। तस्यान्तरायो मयिवा भूः सन्न्यस्ताखिलकर्मणः। शवा अद्यतनादराजन् परतः पञ्चमे हनि। कलेवरं हास्यति स्वं तच्च भस्मी भविष्यति। दह्यमानेऽग्निभिर्देहे पत्युः पत्नी सहोटजे। बहिः स्थितां पतिं साध्वे तमग्निमनुवेक्ष्यति। विदुरस्तु तदाश्चर्यं निशाम्य कुरु नन्दन। हर्षशोकयुतस्तस्मात् गन्ता तीर्थनिषेवकः। इत्युक्त्वाथारुहत्स्वर्गं नारदः सह तुम्बुरुः। युधिष्ठिरो वचस्तस्य हृदि कृत्वा जहाच्छुचः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने त्रयोदशोत्सवः। श्रीकृष्णार्पणमस्तु।